ब्रह्मणस्पत शृण्वन्नो श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतो श्रीमहासरस्वत्यै नमः। गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्री गुरुभ्यो नमः। हरिः ॐ। ममाग्ने वर्चो विहवेष्वस्तु वयं ते नानास्तनुवं मह्यं न मन्दां प्रजशश्चतस्रस्त्वयाध्यक्षेण पृतनाजयेम। मम देवा विहवे सन्तु सर्व इन्द्रवन्तो मरुतो विष्णुरग्निः। ममान्तरिक्षमुरुगोपमस्तु मह्यं वाजः पवत कामे अस्मिन्। मयि देवा द्रविणमायजन्तां मय्याशीरस् मयि देवहूतिः। दैव्या होतारामनिषन्त पूर्वे निष्ठास्याम तनुवा सुवीराः। मह्यं यजन्त मम यानि हव्याकोटिः मनसो मे अस्तु। ये नामानिगाङ्गतवत्सनाहं विश्वे देवासो अधिवोचता मे। देवीश्वरर्वेरुणकृण विश्वे देवास इह वीरयत्रो। माहास्महि प्रजया मातनोभिर्मानधामद्विषते सोमराजन्। अग्निर्मन्यौ मृदुनुदन् पुरस्तादप्तो गोपा परिपाहि नस्तो। प्रत्यञ्चायन्तु निकृतः पुनस्ते वैशां चित्तं प्रबुधा विनेशतो। धाता धातॄणां भुवनस्य यस्पतिर्देवगो सवितारमभिमादिशाहो। इमं यज्ञमश्विनो बृहस्पतिर्देव पान्तु यजमानन्यर्थात्। पुरोयचानो महिषः शर्म यगोसरस्मिन् पुरोतं पुलक्षो सन प्रजायै हर्यश्वमृळयेन्द्रपानो रीरिषोमापराधाः। येन सपत्ना अपते भवन्तीन्द्राग्निभ्यः महेतान्। वशमो रुद्रा आदित्या उपरि स्पृशन्मोग्रम् अर्वाञ्चमिन्द्रममुतो हवामहे। जिद्धनजितस्वजिद्यः इमं यज्ञं विहवेजुषस्वास्य कुर्म इव मे दिनन्ताम्। वाचमजनयन्त देवास्तां विश्वरूपां सा नो मन्द्रे समूर्जन्युहानाभि। अयं मुहूर्तः सुमुहूर्तोऽस्तु यत् मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्तानुकूल्यता शुभफलवाप्त सिद्धिरस्तु। వినాయక పూజ చేస్తుంది. ఎస్.